ह्रीं जपातु सुरसङ्घासं कास्यपेहि महानुदे तपोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरा यदि सङ्गं तुषारापं शृणुदावसम्भवं नमामि स्वसिनं सोमं सम्भुर्गोकुटभूषणा धरणीगर्भसम्भूतं विद्युत्कान्ते सदप्रभा कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् श्यामं रूपेणं प्रतिबम्बुधा सौम्यं सौम्यं गुणापेदं तं बुधं प्रणमाम्यहम् देवानं च ऋषीणां च गुरुकण्ठनसन्निभा बुद्धिभूतं त्रिलोके सन्तं नमामि बृहस्पते देवकुन्दं मृणालाभं वेद्यानं परमं गुरो सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनं समाभासं रविपुत्रं यमागजा छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् कायो महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहु प्रणमाम्यहम् पुष्पसङ्गासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतु प्रणमाम्यहम्